अथनासदीय सूक्तम् ओम नासदासीन्नो सदासीत् तदानीम् नासीद्रजो नो व्योमा परोयत् किमावरीवः कुहकस्य शर्मन् अम्भः किमासीत् गहनं गभीरम् न मृत्युरमृतन्तर्हिना रात्रिया अह्न आसीत् प्रकेतः आनीदवातग्स्वधया तदेकम् तस्माद्धान्यन्न परः किञ्चनासा तम आसीत्तमसा गूढमग्रे प्रकेतम् सलिलगुं सर्वमा इदं तुच्छेनाभ्वपिहितं यदासीत् तमसस्तन्महिना जायतैकम् कामस्तदग्रे समवर्तताधि मनसो रेतः प्रथमं यदासीत् सतो बन्धुमसति निरविन्दन् हृदि प्रतीष्या कवयो मनीषा तिरश्चीनो वितततो रश्मिरेषाम् अथस्विदासीदुपरिस्विदासीत् रेतोधा आसन्महिमान आसन् स्वधा अवस्तात् प्रयतिः परस्तात् को अद्धावेदक इह प्रवोचत् कुत आजाता कुत इयं विसृष्टिः अर्वाग्देवा अस्य विसर्जनाय अथा को वेदयत आबभूव इयं विसृष्टिर्यत आबभूव यदि वा दधे यदि वा न यो अस्याध्यक्षः परमे व्योमन् सो अंगवेद यदि वा न वेद किग्स्विद्वनङ्क उस वृक्ष आसीत् यतोद्यावा पृथिवीनिष्टतक्षुः मनीषिणो मनसा पृच्छते दुतत् यदध्यतिष्ठद्भुवनानि धारयन् ब्रह्मवनं ब्रह्म स वृक्ष आसीत् यतोद्यावा पृथिवीनिष्टतक्षुः मनीषिणो मनसा विब्रवीमिवः ब्रह्माध्यतिष्ठद्भुवनानि धारयन् ॐ शान्ति शान्ति शान्तिः इति नासदीयसूक्तम् हरिः ॐ।
श्री कृष्णार्पणमस्तु।